श्रीगणेशाय नमः। ॐ पद्मानने पद्मिनी पद्मपत्रे पद्मप्रिये पद्मदलायताक्षी विश्वप्रिये विश्वमनोनुकूले त्वत्पादपद्मं मयि सन्निधत्स्व। पद्मानने पद्मपूरो पद्माश्री पद्मसम्भवे तन्मे भजसिं पद्माक्षी येन सौख्यं लभाम्यहम्। अश्वदायै गोदायै धनदायै महाधने धनं मे जुषतां देवी सर्वकामांश्च देहि मे। पुत्रपौत्रं धनं धान्यं हस्त्यश्वादिगवेरथं प्रजानां भवसि माता आयुष्मन्तं करोतु मे। धनमग्निर्धनं वायुर्धनं सूर्योर्धनं वसुः धनमिन्द्रो बृहस्पतिर्वरुणो धनमस्तु मे। वैनतेय सोमं पिबतु वृत्रः सोमं धनस्य सोमिनो मह्यं ददातु सोमिनः। न क्रोधो न च मात्सर्यं न लोभो नाशुभामतिः भवन्ति कृतपुण्यानां भक्तानां श्रीसूक्तं जापिनाम्। सरसिजनिलये सरोजहस्ते धवलतरां शुकगन्धमाल्यशोभे भगवति हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरे प्रसीद मह्यम्। श्रीर्वर्चस्वमायुष्यमारोग्यमाविधाच्छोभमानं महीयते धान्यधनं पशुं बहुपुत्रलाभं शतसंवत्सरं दीर्घमायुः। ॐ महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात्। ॐ महालक्ष्म्यै च विद्महे महश्रियै च धीमहि तन्नः श्रीः प्रचोदयात्। विष्णुपत्नीं क्षमां देवीं माधवीं माधवप्रियां लक्ष्मीं प्रियसखीं देवीं नमामच्युतवल्लभाम्। चन्द्रप्रभां लक्ष्मीमैशानीं सूर्याभां लक्ष्मीमैश्वरीं चन्द्रसूर्याग्निसङ्काशां श्रियं देवीमुपास्महे। श्रीगणेशाय नमः। ॐ पद्मानने पद्मिनी पद्मपत्रे पद्मप्रिये पद्मदलायताक्षी विश्वप्रिये विश्वमनोनुकूले त्वत्पादपद्मं मयि सन्निधत्स्व। पद्मानने पद्मपूरो पद्माश्री पद्मसम्भवे तन्मे भजसिं पद्माक्षी येन सौख्यं लभाम्यहम्। अश्वदायै गोदायै धनदायै महाधने धनं मे जुषतां देवी सर्वकामांश्च देहि मे। पुत्रपौत्रं धनं धान्यं हस्त्यश्वादिगवेरथं प्रजानां भवसि माता आयुष्मन्तं करोतु मे। धनमग्निर्धनं वायुर्धनं सूर्योर्धनं वसुः धनमिन्द्रो बृहस्पतिर्वरुणो धनमस्तु मे। वैनतेय सोमं पिबतु वृत्रः सोमं धनस्य सोमिनो मह्यं ददातु सोमिनः। न क्रोधो न च मात्सर्यं न लोभो नाशुभामतिः भवन्ति कृतपुण्यानां भक्तानां
श्रीसूक्तं जापिनाम् सरसिजनिलये सरोजहस्ते धवलतरांशुक गन्धमाल्यशोभे भगवति हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरे प्रसीद मह्यम्। श्रीर्वर्चस्वमायुष्यमारोग्यमाविधाच्छोभमानं महीयते धान्यधनं पशुं बहुपुत्रलाभं शतसंवत्सरं दीर्घमायुः। ॐ महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात्। ॐ महालक्ष्म्यै च विद्महे महश्रियै च धीमहि तन्नः श्रीः प्रचोदयात्। विष्णुपत्नीं क्षमां देवीं माधवीं माधवप्रियां लक्ष्मीं प्रियसखीं देवीं नमामच्युतवल्लभाम्। चन्द्रप्रभां लक्ष्मीमैशानीं सूर्याभां लक्ष्मीमैश्वरीं चन्द्रसूर्याग्निसङ्काशां श्रियं देवीमुपास्महे। श्रीगणेशाय नमः। ॐ पद्मानने पद्मिनी पद्मपत्रे पद्मप्रिये पद्मदलायताक्षी विश्वप्रिये विश्वमनोनुकूले त्वत्पादपद्मं मयि सन्निधत्स्व। पद्मानने पद्मपूरो पद्माश्री पद्मसम्भवे तन्मे भजसिं पद्माक्षी येन सौख्यं लभाम्यहम्। अश्वदायै गोदायै धनदायै महाधने धनं मे जुषतां देवी सर्वकामांश्च देहि मे। पुत्रपौत्रं धनं धान्यं हस्त्यश्वादिगवेरथं प्रजानां भवसि माता आयुष्मन्तं करोतु मे। धनमग्निर्धनं वायुर्धनं सूर्योर्धनं वसुः धनमिन्द्रो बृहस्पतिर्वरुणो धनमस्तु मे। वैनतेय सोमं पिबतु वृत्रः सोमं धनस्य सोमिनो मह्यं ददातु सोमिनः। न क्रोधो न च मात्सर्यं न लोभो नाशुभामतिः भवन्ति कृतपुण्यानां भक्तानां श्रीसूक्तं जापिनाम्। सरसिजनिलये सरोजहस्ते धवलतरांशुक गन्धमाल्यशोभे भगवति हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरे प्रसीद मह्यम्। श्रीर्वर्चस्वमायुष्यमारोग्यमाविधाच्छोभमानं महीयते धान्यधनं पशुं बहुपुत्रलाभं शतसंवत्सरं दीर्घमायुः। ॐ महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात्। ॐ महालक्ष्म्यै च विद्महे महश्रियै च धीमहि तन्नः श्रीः प्रचोदयात्। विष्णुपत्नीं क्षमां देवीं माधवीं माधवप्रियां लक्ष्मीं प्रियसखीं देवीं नमामच्युतवल्लभाम्। चन्द्रप्रभां लक्ष्मीमैशानीं सूर्याभां लक्ष्मीमैश्वरीं चन्द्रसूर्याग्निसङ्काशां श्रियं देवीमुपास्महे। श्री
श्रीगणेशाय नमः। ॐ पद्मानने पद्मिनी पद्मपत्रे पद्मप्रिये पद्मदलायताक्षी विश्वप्रिये विश्वमनोनुकूले त्वत्पादपद्मं मयि सन्निधत्स्व। पद्मानने पद्मपूरो पद्माश्री पद्मसम्भवे तन्मे भजसिं पद्माक्षी येन सौख्यं लभाम्यहम्। अश्वदायै गोदायै धनदायै महाधने धनं मे जुषतां देवी सर्वकामांश्च देहि मे। पुत्रपौत्रं धनं धान्यं हस्त्यश्वादिगवेरथं प्रजानां भवसि माता आयुष्मन्तं करोतु मे। धनमग्निर्धनं वायुर्धनं सूर्योर्धनं वसुः धनमिन्द्रो बृहस्पतिर्वरुणो धनमस्तु मे। वैनतेय सोमं पिबतु वृत्रः सोमं धनस्य सोमिनो मह्यं ददातु सोमिनः। न क्रोधो न च मात्सर्यं न लोभो नाशुभामतिः भवन्ति कृतपुण्यानां भक्तानां श्रीसूक्तं जापिनां। सरसिजनिलये सरोजहस्ते धवलतरां शुकगन्धमाल्यशोभे भगवति हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरे प्रसीद मह्यम्। श्रीर्वर्चस्वमायुष्यमारोग्यमाविधाच्छोभमानं महीयते धान्यधनं पशुं बहुपुत्रलाभं शतसंवत्सरं दीर्घमायुः। ॐ महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात्। ॐ महालक्ष्मी च विद्महे महश्रियै च धीमहि तन्नः श्रीः प्रचोदयात्। विष्णुपत्नीं क्षमां देवीं माधवीं माधवप्रियां लक्ष्मीं प्रियसखीं देवीं नमामच्युतवल्लभां। चन्द्रप्रभां लक्ष्मीमैशानीं सूर्याभां लक्ष्मीमैश्वरीं चन्द्रसूर्याग्निसङ्काशां श्रियं देवीमुपास्महे। श्रीगणेशाय नमः। ॐ पद्मानने पद्मिनी पद्मपत्रे पद्मप्रिये पद्मदलायताक्षी विश्वप्रिये विश्वमनोनुकूले त्वत्पादपद्मं मयि सन्निधत्स्व। पद्मानने पद्मपूरो पद्माश्री पद्मसम्भवे तन्मे भजसिं पद्माक्षी येन सौख्यं लभाम्यहम्। अश्वदायै गोदायै धनदायै महाधने धनं मे जुषतां देवी सर्वकामांश्च देहि मे। पुत्रपौत्रं धनं धान्यं हस्त्यश्वादिगवेरथं प्रजानां भवसि माता आयुष्मन्तं करोतु मे। धनमग्निर्धनं वायुर्धनं सूर्योर्धनं वसुः धनमिन्द्रो बृहस्पतिर्वरुणो धनमस्तु मे। वैनतेय सोमं पिबतु वृत्रः सोमं धनस्य सोमिनो मह्यं ददातु सोमिनः। न क्रोधो न च मात्सर्यं न लोभो नाशुभामतिः भवन्ति कृतपुण्यानां भक्तानां
श्रीसूक्तं जापिनाम् सरसिजनिलये सरोजहस्ते धवलतरांशुक गन्धमाल्यशोभे भगवति हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरे प्रसीद मह्यम्। श्रीर्वर्चस्वमायुष्यमारोग्यमाविधाच्छोभमानं महीयते धान्यधनं पशुं बहुपुत्रलाभं शतसंवत्सरं दीर्घमायुः। ॐ महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात्। ॐ महालक्ष्म्यै च विद्महे महश्रियै च धीमहि तन्नः श्रीः प्रचोदयात्। विष्णुपत्नीं क्षमां देवीं माधवीं माधवप्रियां लक्ष्मीं प्रियसखीं देवीं नमामच्युतवल्लभाम्। चन्द्रप्रभां लक्ष्मीमैशानीं सूर्याभां लक्ष्मीमैश्वरीं चन्द्रसूर्याग्निसङ्काशां श्रियं देवीमुपास्महे। श्रीगणेशाय नमः। ॐ पद्मानने पद्मिनी पद्मपत्रे पद्मप्रिये पद्मदलायताक्षी विश्वप्रिये विश्वमनोनुकूले त्वत्पादपद्मं मयि सन्निधत्स्व। पद्मानने पद्मभूरो पद्माश्री पद्मसम्भवे तन्मे भजसिं पद्माक्षी येन सौख्यं लभाम्यहम्। अश्वदायै गोदायै धनदायै महाधने धनं मे जुषतां देवी सर्वकामांश्च देहि मे। पुत्रपौत्रं धनं धान्यं हस्त्यश्वादिगवेरथं प्रजानां भवसि माता आयुष्मन्तं करोतु मे। धनमग्निर्धनं वायुर्धनं सूर्योर्धनं वसुः धनमिन्द्रो बृहस्पतिर्वरुणो धनमस्तु मे। वैनतेय सोमं पिबतु वृत्रः सोमं धनस्य सोमिनो मह्यं ददातु सोमिनः। न क्रोधो न च मात्सर्यं न लोभो नाशुभामतिः भवन्ति कृतपुण्यानां भक्तानां श्रीसूक्तं जापिनाम्। सरसिजनिलये सरोजहस्ते धवलतरांशुक गन्धमाल्यशोभे भगवति हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरे प्रसीद मह्यम्। श्रीर्वर्चस्वमायुष्यमारोग्यमाविधाच्छोभमानं महीयते धान्यधनं पशुं बहुपुत्रलाभं शतसंवत्सरं दीर्घमायुः। ॐ महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात्। ॐ महालक्ष्म्यै च विद्महे महश्रियै च धीमहि तन्नः श्रीः प्रचोदयात्। विष्णुपत्नीं क्षमां देवीं माधवीं माधवप्रियां लक्ष्मीं प्रियसखीं देवीं नमामच्युतवल्लभाम्। चन्द्रप्रभां लक्ष्मीमैशानीं सूर्याभां लक्ष्मीमैश्वरीं चन्द्रसूर्याग्निसङ्काशां श्रियं देवीमुपास्महे। इति श्रीलक्ष्मीसूक्तं सम्पूर्णम्।